अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पाकिस्तान देशं विरुध्य भारत प्रशासनेन प्राप्तः कूटनीतिकः जयः। अनेके देशाः आतंकवाद विरोधे भारतं समर्थितवन्तः। अद्य विदेशं गतस्य प्रतिनिधिमण्डलत्रयस्य स्यात् स्वदेशं प्रत्यावर्तनम्। देशस्य पूर्वोत्तरभागे गंभीरा जायमाना स्थितिः। केन्द्रप्रशासनेन स्थितौ दृष्टिः सन्धार्यते। सहायताकार्येषु संलग्ना वायुसेनां समेत्य अनेकानि दलानि सन्ति। संयुक्तराज्यामेरिकादेशस्य कांग्रेस सांसदः रिच मैककॉर्मिक इत्येषः प्रधानमन्त्रिणा मोदी इत्येतं भारतस्य प्रभावशाली नेतृत्वेन प्रतिपादितवान्। तत्रैव संयुक्तराज्यामेरिकादेशस्य द्वितीया महिला उषा वेन्स इत्येषा स्वीयसन्ततिभिः समं कृतं प्रधानमन्त्रिणा समं मेलनं स्मृतवती। अयोध्यानगरे सरयू नदी तटात् राममन्दिरं यावत् उत्सवमयं वातावरणम्। अद्य प्रभृति श्रीराम राजसभा आयोजिता स्यात्। तदीय बालस्वरूपस्य प्राणप्रतिष्ठापरम् अनुष्ठानमपि आयोजितं भवेत्। भगवता रामेण समं मातुः सीतायाः अथ हनुमतः अपि तत्र मूर्तिः प्रतिष्ठापिता स्यात्। अपि च क्रीडावार्तायाम् अद्य अहमदाबाद स्थिते नरेन्द्र मोदीति क्रीडाङ्गणे ऐषमः IPL क्रिकेट प्रतियोगितायाः निर्णायकचक्रीया स्पर्धा। रॉयल चैलेंजर्स बेंगलुरु पंजाब किंग्स इत्येतयोः दलयोः मध्ये भवेत् निर्णायकक्रमिकं साम्मुख्यम्। इदानीं वार्ताः विस्तरेण। सर्वदलीय प्रतिनिधिमण्डलं पृथक् पृथक् देशेषु गत्वा ऑपरेशन सिन्दूर इत्येतस्य विशेषाभियानस्य सफलताम् अथ आतंकवादम् आलक्ष्य भारतस्य पक्षम् उपस्थापयन्ति। एतेषु कतिपय प्रतिनिधिमण्डलानां यात्रा सम्पूरितं गता। अतः अद्य विदेशं गतस्य प्रतिनिधिमण्डलत्रयस्य स्वदेशं प्रत्यावर्तनं भवति। अत्रान्तरे पाकिस्तान देशं विरुध्य भारतप्रशासनेन कूटनीतिकः जयः प्राप्तः। अनेके देशाः आतंकवाद विरोधे भारतस्य समर्थनं कृतवन्तः। पूर्वोत्तरराज्येषु अनारतं जायमानेन अत्यधिकवृष्टिकारणेन भूस्खलनेन च स्थितिः इतोपि गंभीरा जायमाना अस्ति। असमराज्ये अपि भयावहा स्थितिः एव अस्ति। जलौघकारणेन तत्र 5 लक्षाधिकजनाः दुष्प्रभाविताः जाताः सन्ति। तत्रैव मृत्युङ्गतानां संख्या अपि संवर्धते। सोमवासरे मुख्यमंत्री हिमंता बिस्वा शर्मा इत्येषः जलौघप्रभावितक्षेत्राणि निरीक्षितवान्। अवधेयं यत् ऋतुविभागानुसारम् असमराज्यस्य अधिकांशस्थानेषु मध्यमवर्षायाः संभावना अस्ति। तत्रैव कतिपयस्थानेषु अतिवृष्टेः अपि अनुमानं प्रकटितमस्ति। असमराज्ये जलौघस्थितौ केन्द्रप्रशासनं दृष्टिं सन्धारयति। तावत् गृहमन्त्री अमितशाहः तत्रत्यं प्रशासनं सर्वसम्भवसाहाय्यं समाश्वासितवान्। ध्येयं यत् मणिपुर त्रिपुरा राज्ययोः अपि वृष्ट्याधिक्येन स्थितिः गंभीरा जायमाना अस्ति इति निधाय राज्ये वायुसेनां समेत्य राष्ट्रियापत् राज्यापत् प्रतीकारमोचनबलस्य भारतीयसेनायाः च बलानि नियोजितानि सन्ति। संयुक्तराज्यामेरिकादेशस्य कांग्रेस सांसदः रिच मैककॉर्मिक इत्येषः प्रधानमन्त्रिणं नरेन्द्र मोदी इत्येतं भारतस्य प्रभावशाली नेतृत्वेन प्रतिपादितवान्। तत्रैव संयुक्तराज्यामेरिकादेशस्य द्वितीया महिला उषा वेन्स इत्येषा अपि स्वीयसन्ततिभिः समं पूर्वं कृतं प्रधानमन्त्रिणा समं मेलनं स्मृतवती। प्रधानमन्त्री नरेन्द्र मोदी गतदिने अन्ताराष्ट्रिय वायुपरिवहन संघस्य 81तमं वार्षिकोपवेशनं सम्बोधितवान्। नवदिल्ल्याः भारतमण्डपम् इत्यत्र समायोज्यमाने उपवेशने प्रायः 1600 अपि अधिकं प्रतिभागिनः सहभागितां समाचरन्ति। एतस्मिन् सम्मेलने विमाननोद्योगजगता सम्बद्धेषु विभिन्नेषु उपक्रमेषु चर्चा जायमाना अस्ति।
तावत् प्रधानमन्त्री नरेन्द्र मोदी स्वीये सम्बोधने विमाननक्षेत्रे गते दशके सञ्जातां प्रगतिम् उल्लेखितवान्। प्रधानमन्त्री कथितवान् यत् साम्प्रतं भारतम् आत्मविश्वासेन समम् अग्रे वर्धते। भारत और विदेशी एयरलाइंस को मिलाकर हर साल करीब 24 करोड़ यात्री 240 मिलियन पैसेंजर्स हमारे यहाँ उड़ान भरते हैं, यानी दुनिया के ज्यादातर देशों की टोटल पॉपुलेशन से भी कहीं ज्यादा। और 2030 तक ये संख्या 50 करोड़ 500 मिलियन पैसेंजर तक पहुंचने की संभावना है। आज भारत में 3.5 मिलियन मेट्रिक टन सामान एयर कार्गो से ट्रांसपोर्ट होता है। इस डेकेड के अंत तक ये भी बढ़कर 10 मिलियन मेट्रिक टन तक पहुंचने वाला है। तत्रैव अन्ताराष्ट्रिय वायु परिवहन संघस्य 81तमं वार्षिकोपवेशनं सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी भारतीय विमाननक्षेत्रे महिलानां समेधमानां भूमिकां प्रशंसितवान्। सहैव असौ विमानन सुरक्षां भारतस्य शीर्ष प्राथमिकतात्वेन प्रतिपादितवान्। साथियों, एविएशन में सुरक्षा को हमने हमेशा टॉप प्रायोरिटी पर रखा है। आईकाओ के ग्लोबल स्टैंडर्ड से भारत ने अपने नियमों को अलाइन किया है। हाल ही में आईकाओ की सेफ्टी ऑडिट ने हमारे प्रयासों को सराहा है। एशिया पैसिफिक मिनिस्ट्रियल कॉन्फ्रेंस में दिल्ली डिक्लेरेशन एडॉप्ट होना भारत के कमिटमेंट का प्रमाण है। भारत हमेशा ओपन स्काइज और ग्लोबल कनेक्टिविटी के समर्थन में खड़ा रहा है। हम शिकागो कन्वेंशन के सिद्धांतों का समर्थन करते हैं। पराग्वे इत्येतस्य देशस्य राष्ट्रपतिः सेंटियागो पेना पेलासियोस इत्येषः भारतयात्रारतः अस्ति। गतदिने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राष्ट्रपतिभवने तदीयं स्वागतं कृतवती। तदीये सम्माने भोजमपि आयोजितवती। तत्रैव नवदिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी अथ पराग्वे देशस्य राष्ट्रपतिः सेंटियागो पेना पेलासियोस इत्येषः प्रधानमन्त्रिमण्डलस्तरीयां वार्तां कृतवन्तौ। अत्रान्तरे भारत पैराग्वे देशयोः मध्ये विभिन्नेषु क्षेत्रेषु सहयोगसमेधनम् उद्दिश्य सहमतिः समाचरिता। अग्रे वर्धामहे। भारतात् वियतनाम देशं प्रति नीतानां भगवतः बुद्धस्य अवशेषाणां साम्प्रतं यावत् 14 मिलियन संख्याकाः जनाः दर्शनं कृतवन्तः। अस्याः वार्तायाः सूचनां विदेशमन्त्री डॉक्टर एस जयशंकरः सामाजिके सञ्जालपटले एक्स इत्यत्र प्रकाशितवान्। विदेशमन्त्री उक्तवान् यत् भारत वियतनाम देशयोः मध्ये पुरातन सांस्कृतिक आध्यात्मिक सम्बन्धानाम् उत्सवः परिपाल्यते। 14 मिलियन संख्याकाः श्रद्धालवः बौद्ध पवित्रावशेषान् प्रति सम्मानम् अभिव्यक्तवन्तः, प्रार्थनां च विहितवन्तः। भारतात् यात्रां सम्पूरितानाम् एतेषाम् अवशेषाणां प्रदर्शनी शताब्दीभ्यः अस्माकं मैत्रीपूर्ण सम्बन्धानाम् अभिव्यक्तित्वेन अस्ति। ओडिशा राज्यस्य सम्बलपुरस्थले केन्द्रीयमन्त्री धर्मेन्द्र प्रधानः शीतलषष्ठी यात्रायां सम्मिलितः अभवत्। अत्रान्तरे केन्द्रीयमन्त्री उक्तवान् यत् शीतलषष्ठीति पर्वणः अवसरे महाप्रभोः शिवस्य मातुः पार्वत्याः च विवाहः सम्पन्नः। अत्रावसरे महादेवः पार्वतीदेव्या सह नगरपरिक्रमां करिष्यति। इतः एव भगवद्भक्तमध्ये साक्षात् सम्पर्कः स्थापितः भविष्यति। इदानीं सम्पूर्णे अपि नगरे शीतलषष्ठीति पर्व सोत्साहं परिपाल्यमानमस्ति। एतत् आध्यात्मनगरम् अथ शीतलषष्ठीति पर्व अस्माकं परिचयख्यापकमस्ति। लोकसभायाः अध्यक्षः ओम बिड़ला इत्येषः भारतीयशिष्टमण्डलेन सह लिस्बन् नगरं सम्प्राप्तवान्। अत्रावधौ लोकसभाध्यक्षः तुवालु इत्येतस्य गृह जलवायु संस्कृति विभागानां मन्त्रिणा मैना वकाफुआ इत्यमुना सह मन्त्रणां समाचरितवान्। अत्रावसरे तुवालु देशेन जम्मूकश्मीरस्य पहलगाम आतङ्क्याक्रमणस्य कठोरनिन्दां कृतवान् अथ भारतस्य कार्याचरणम् उचितं प्रतिपादितवान्। लोकसभाध्यक्षः भारतस्य ऑपरेशन सिन्दूराभियानस्य विषये सूचनां तत्र प्रदत्तवान्।
रामनगर्याम् अयोध्यायां श्रीरामजन्मभूमिपरिसरे भव्यस्य दिव्यस्य च राममन्दिरस्य प्रथमतले स्थापितायाः श्रीरामराजसभायाः अन्येषां च 14 विग्रहाणां प्राणप्रतिष्ठायाः कार्यक्रमः धार्मिकवातावरणे समारब्धः। कार्यक्रमस्य शुभारम्भः प्रायश्चित्तकर्मपूजनेन समम् अभवत्। तदनु सरयूतटे 9 कलशानां सरयूनद्याः पूजनस्य कार्यक्रमः सम्पन्नः। एतस्मिन् कार्यक्रमे श्रीरामजन्मभूमि तीर्थक्षेत्र ट्रस्ट इत्येतस्य सदस्यः डॉक्टर अनिल मिश्रः यजमानत्वेन आसीत्। तावत् तत्सम्बद्धं कर्मकाण्डं वाराणस्याः आचार्य जयप्रकाशं समेत्य अन्ये वैदिकाचार्याः समनुष्ठितवन्तः। तदनन्तरं भूयोपि 400 मातृशक्तिभिः सरयूतटात् कलशयात्रा सम्पूरिता। एतस्यां कलशयात्रायां महिलाः पारम्परिकरीत्या धार्मिकगीतस्य च माध्यमेन सम्पूर्णं वातावरणं स्वस्मै आराध्याय श्रीरामाय समर्पयन्ति आसन्। क्रीडावार्तायां तावत् ऐषमः IPL इत्येतस्यां क्रिकेट् प्रतियोगितायां द्वितीयोपान्त्यचक्रीया स्पर्धा अहमदाबादस्य नरेन्द्र मोदी क्रीडाङ्गणे सञ्जाता, यत्र मुम्बै इण्डियन्स् इत्येतत् दलविरुद्धं पंजाब किंग्स् इत्येतेन दलेन 5 ओभरक्षापुरस्सरं विजयः अवाप्तः। साम्प्रतं प्रतितायाः प्रतियोगितायाः 18 संस्करणस्य निर्णायकस्पर्धायां रॉयल चैलेंजर्स बेंगलुरु इत्येतत् दलविरुद्धं पंजाब किंग्स् इत्येतत् दलं सन्नद्धम् अस्ति। दलद्वयम् एव IPL इत्येतस्याः विजेतृजयन्तीं प्रथमतः स्वायत्तीकर्तुम् अद्य प्रयतेत इति अवधातव्यम्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः पुनः उपस्थास्यामः। तावत् शुभं भूयात्।